सिद्धान्तरहस्यं श्रावणश्यामले पक्षे एकादश्यां महानिशे साक्षात् भगवता प्रोक्तं तदक्षरः स उच्यते ब्रह्मसम्बन्धकरणात् सर्वेषां देहजीवयो सर्वदोषनिवृत्तेः दोषः पञ्चविद्याः स्मृता सहजादेशकालोत्था लोकवेदनिरूपिता संयोगजाश्च स्पर्शजाश्च न मन्तव्यः कथंचन अन्यथा सर्वदोषाणां न निवृत्ति कथंचन असमर्पितवस्तूनां तस्माद्वर्जनम् आचरेत् निवेदेभिः समर्पेव सर्वं कुर्याद् इति स्थितिः न मतं देवदेवस्य सामीभुक्तः समर्पणम् तस्मादादौ सर्वे कार्ये सर्वे वस्तु समर्पणम् दत्तापहारवचनं तथा च सकलं हरे न ग्राह्यम् इति वाक्यं हि भिन्नमार्गपरमतम् सेवकाणां यथा लोके व्यवहार प्रसिद्धयति तथा कार्यसमर्पेव सर्वेषां ब्रह्मता तथा गङ्गात्वत् सर्वदोषाणां गुणदोषादिवर्णना गङ्गात्वेन निरूप्या स्यात् तद्व्याप्ति चैव हि इति श्रीमद्वल्लभाचार्यविरचितं सिद्धान्तरहस्यं सम्पूर्णम्।